हरि ओम श्री कृष्ण परमात्मने नमः। अद सप्तदशाध्यायः श्रद्धात्रय विभाग योगम। इदिल வந்து நாம் இன்னைக்கு 6ல இருந்து படிக்கலாம். कर्षयन्द शरीरस्थं भूतग्राम मचेतसः मां चैवान्द शरीरस्थं तान् विद्यासुर निश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदा दानं तेषां वेदमिमं शृणु आयुसत्त्वबलारोग्यं सुखप्रीति विवर्धनाः रस्या स्निग्धा स्थिरा हृदया आहारा सात्विक प्रियाः कड्म्ल लवणात्युष्णं तीक्ष्ण रूक्ष विदाहिनः आहारा राजसस्येष्टा दुःखशोकामय प्रदाः यादयामं गदरसं पूदिपर्युषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामस प्रियम. இப்போ பார்க்கலாம். कर्षयन्द शरीरस्थं भूतग्राममचेतसः कर्षयन्द शरीरस्थं भूतग्राममचेतसः मां चैवान्द शरीरस्थं तान् विद्यासुरनिश्चयान् मां चैवान्द शरीरस्त्वं तान् विद्यासुरनिश्चयान् कर्षयन्द शरीरस्त्वं भूतग्राममचेतसः मां चैवान्द शरीरस्त्वं तान् विद्यासुरनिश्चयान्. नेक्स्ट. आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदा दानं तेषां वेदमिमं शृणु यज्ञस्तपस्तदा दानं तेषां वेदमिमं शृणु आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदा दानं तेषां वेदमिमं शृणु आयुस्सत्त्वबलारोग्यं सुखप्रीतिविवर्धनाः आयुस्सत्त्वबलारोग्यं सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृदया आहारा सात्विकप्रियाः रस्या स्निग्धा स्थिरा हृदया आहारा सात्विकप्रियाः आयुस्सत्त्वबलारोग्यं सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृदया आहार सात्विकप्रियाः कड्म्ल लवणात्युष्णं कड्म्ल लवणात्युष्णं तीक्ष्णरूक्षविदाहिनः तीक्ष्णरूक्षविदाहिनः आहारो राजसस्येष्टा दुःखशोकामयप्रदाः आहार राजसस्येष्टा दुःखशोकामयप्रदाः कड्म्लव लवणात्युष्ण तीक्ष्णरूक्षविदाहिनः
आहार राजसस्येष्टा दुःखशोकामयप्रदाः यादयामं गदरसं ऊदिपर्युषितं च यद् यादयामं गदरसं ऊदिपर्युषितं च यद् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियं यादयामगदरसम् ऊदिपर्युषितं च यत् उच्छिष्टमपि चामेद्यं भोजனம் தாமசப்ரியம். எல்லாரும் சப்ஸ்கிரைப் பண்ணுங்க, ஷேர் பண்ணுங்க, எல்லாருக்கும் யூஸ்ஃபுல். ஹரி ஓம் ஸ்ரீ கிருஷ்ண பரமாத்மனே நமஹ. ராம் ராம்.